ॐ नमः शिवाय। शिवजी सदा सहाय। ॐ नमः शिवाय। गुरुजी सदा सहाय। जय गुरुजी। अथ श्री शिव महापुराणे द्वितीयायां रुद्रसंहितायां द्वितीयसतिखण्ड अथ पंचमो अध्यायः। सूत उवाच इत्थकर्णवचस्तस्य ब्रह्मणो मुनिसत्तमः समुदोवाच संनृत्य शङ्करं प्रीतमानसः। नारद उवाच ब्रह्मण विधे महाभाग विष्णुशिष्य महामते अद्भुता कथिता लीला त्वया च शशिमौलिनः गृहीतदारे मदने हृष्टे हि स्वगृहं गते दक्षे च स्वगृहं याते तथा हि त्वयि कर्तरि मानसेषु च पुत्रेषु गतेषु स्वस्वधामसु सन्ध्या कुत्र गता सा च ब्रह्मपुत्री पितृप्रसूः किं चकार च केनैव पुरुषेण विवाहिता एतत् सर्वविशेषेण सन्ध्याया शच्चिहृतं वद। सूत उवाच इत्यकर्णवचस्तस्य ब्रह्मणा पुत्रस्य धीमतः संस्मृत्य शङ्करं भक्त्या ब्रह्म प्रोवाच तत्त्वविता। ब्रह्मोवाच शृणु त्वं च मुने सर्व सन्ध्यायाश्चरितं शुभं यच्छ्रुत्वा सर्वकामिन्यः साध्वयः स्युः सर्वदा मुने। सा च सन्ध्या सुता मेहि मनोजाता पुराद्भवत तपस्तत्त्वा तनुं त्यक्त्वा सैव जाता त्वरुन्धति मेधातिथेः सुता भूत्वा मुनिश्रेष्ठस्य धीमति ब्रह्मविष्णुमहेशान वचनाश्चरितव्रता वव्रे पतिं महात्मानं वसिष्ठं शंसितव्रतम् पतिव्रता च मुख्या द्वन्द्वा पूज्या त्वभीषणा। नारद उवाच कथं तया तपस्तप्तं किमर्थं कुत्र सन्ध्या कथं शरीरं सा त्यक्त्वा भवन्मेधातिथे सुतः कथं वा विहितं देवे ब्रह्म शिवे पतिं वसिष्ठं तु महात्मानं संवव्रे शंसितव्रतम् एतन्मे श्रोष्यमाणाय विस्तरेण पितामह कौतूहलमरुन्धत्या शतिरितं गृहीतत्वतः। ब्रह्म उवाच अहं स्वतनयां सन्ध्यां दृष्ट्वा पूर्वमथात्मनः कामयाशु मनोकाश त्यक्ता शिवभयाश्च सा सन्ध्याया श्रचलितं चितं कामबाणविलोदितं ऋषीणामपि संरुद्धं मानसानां महात्मनां भर्गस्य वचनं श्रुत्वा सोपहासं च मां प्रति आत्मनश्चलितत्वं वे ह्यमर्यादिमृषीन् प्रति कामस्य तादृशं भावं मुनिमोहकरं मुहुः दृष्ट्वा सन्ध्या स्वयं तत्रोपयमायाति दुःखिता ततस्तु ब्रह्मणा शक्ते मदने च मया मुने अन्तर्भूते मयि शिवे गते चापि निजास्पदे आमर्षवशमापन्ना सा सन्ध्या मुनिसत्तमा मम पुत्री विचार्येवं तदा ध्यानपराभवत ध्यायन्ती क्षणमेवाशु पूर्वभृतं मनस्विनी इदं विममृशे सन्ध्या तस्मिन् काले यथोचितं सन्ध्योवाच उत्पन्नमात्रां मां दृष्ट्वा युवतीं मदनेरितः अकार्षीत् सानुरागो यमभिलाषं पिता मम पश्यतां मानसानां च मुनीनां भावितात्मनां दृष्ट्वैव माममर्यादं सकाममभवन्मनः ममापि मद्धितं चित्तं मदनेन दुरात्मना
येन दृष्ट्वा मुनीन् सर्वान् सचलितं मन्मनो वृषं फलमेतस्य पापस्य मदनः स्वयमात्मवान् यस्त्वं शप्शाप कुपितः शम्भोरग्रे पितामहः प्राप्नुयां फलमेतस्य पापस्य स्वधकारिणी तच्छोधनफलं शीघ्रं महमिच्छामि साधनं यन्मां पिता भ्रातरश्च सकामामपरोक्षतः दृष्ट्वा चक्रुस्रूपाहं तस्मान्न मतः पापकृत्परा ममापि कामभावो भूदमर्यदिं समीक्ष्यतान् पत्या इव स्वकेताते सर्वेषु सहजेष्वपि करिष्याम्यस्य पापस्य प्रायश्चित्तमहं स्वयम् आत्मनमग्नो होष्यामि वेदमार्गानुसारतः किं त्वेकां स्थापयिष्यामि मर्यादामिह भूतले उत्पन्नमात्रा न यथा सकामः स्युः शरीरिणः एतदर्थमहं कृत्वा तपः परमदारुणं मर्यादां स्थापयिष्यामि पश्चात् तक्ष्यामि जीवितम् यस्मिच्छरीरे पित्रा मे अभिलाषः स्वयं कृतः भ्रातृभिस्तेन कायेन किञ्चिन्नास्ति प्रयोजनं मया येन शरीरेण तातेषु सहजेषु च उद्भवितः कामभावो न तस्तु कृतसाधनम् इति सञ्चिन्त्य मनसा सन्ध्यां शैलवनं ततः जगाम चन्द्रभागाख्यं चन्द्रभागापगात् यतः अथ तत्र गतां ज्ञात्वा सन्ध्यां गिरिवरं प्रति तपसे नियतात्मानं ब्रह्मवोचामहं सुतं वसिष्ठं संयतात्मानं सर्वज्ञं ज्ञानयोगिनं समीपे स्वे समासीनं वेदाङ्गपारगं ब्रह्मोवाच वसिष्ठपुत्र गच्छ त्वं सन्ध्यां जातां मनस्विनीं तपसे धृतकामां च दीक्षस्वेनां यथाविधि मन्दाक्षमभवत्तस्याः पुरा दृष्टेव कामुकान् युष्मान्मां च तथात्मानं सकामां मुनिसत्तम अनुक्तमूर्त तत्कर्म मृत्युं विमृश्यसा युष्माकमात्मनश्चापि प्राणान् सन्त्यक्तुमिच्छति समर्यादेषु मर्यादां तपसा स्थापयिष्यति तपः कर्तु गतास्तावि चन्द्रभागाख्यभूधरे न भावं तपसत्स्तात सानुजानाति कञ्चन तस्माद्धथोपदेशास्ता प्राप्नोत्विष्ठं तथा कुरु इदं रूपं परित्यज्य निरं रूपान्तरं मुने परिगृह्णान्ति केतस्याः तपश्चर्या निदर्शयन् इदं स्वरूपं भवतो दृष्ट्वा पूर्व यथात्र वाम नाप्नुयास्ताथ किश्चित्त्वे ततो रूपान्तरं कुरु ब्रह्म उवाच नारदेत्यं वसिष्ठो मे समाज्ञप्तोदयायुतः यथास्थिति च मां प्रोच्य ययो सन्धान्तिकं मुनिः तत्र देवसरः पूर्ण समित्तम ददर्श स वसिष्ठोऽथ सन्ध्यां ततोरघामपि तिरस्थया तया रेजे तत्सरः कमलोज्ज्वलम् उद्धबिन्दुसुनक्षत्रं प्रदोषे गगनं यथा मुदिषष्ठाथ तं तत्र सुसंभावां सकौतुकी वीक्षाचक्रे सरस्तत्र बृहल्लोहितसंज्ञकं चन्द्रभागा नदी तस्मात् प्रकारात् दक्षिणां बुधिं
यान्ति सा चैव दुद्रश्ये तेन सानुगिरिर्महं निर्भिद्ध पश्चिमं सा तु चन्द्रभागस्य सा नदी यथा हिमवतो गङ्गा तथा गच्छति सागरं तस्मिन् गिरौ चन्द्रभागे बृहल्लोहिततिरगाम सन्ध्यां दृष्ट्वाथ पप्रच्छ वसिष्ठः सादरं तदा वसिष्ठ उवाच किमर्थमागता भद्रे निर्जनं त्वं महीधरं कस्य वा तनया किं वा भवत्यापि किचिर्षितम् एतदिच्छाम्यहं श्रोतुं वद गुह्यं न चेत् भवेत् वदनं पूर्णचन्द्राभं निःश्रेष्ठं वा कथं तव ब्रह्म उवाच तच्छ्रुत्वा वचनं तस्य वसिष्ठस्य महात्मनः दृष्ट्वा च तं महात्मानं ज्वलन्तमिव पावकं शरीरधृगब्रह्मचर्य विलसन्तं जटाधरं सादरं प्रणिपत्याथ सन्ध्योवाच तपोधनं सन्ध्योवाच यदर्थमागता शैलं सिद्धं तन्मे निबोधः तव दर्शनमात्रेण यन्मे तेस्तस्यति वातिभिः तपश्चर्तुमहं ब्रह्मन् निर्जनं शैलमागता ब्रह्मणोऽहं सुता जाना नाम्ना सन्ध्येति विश्रुता यदि ते युज्यते सह्यं मां त्वं समुपदेशय एतच्चिकीर्षितं गुह्यं नान्ये किञ्च विद्यते अज्ञात्वा तपसोभावं तपोवनमुपाश्रिता चिन्तया परिशुष्येऽहं वेपते हि मनोमन ब्रह्म उवाच आकर्ण्य तस्या वचनं वसिष्ठो ब्रह्मवित्तमः स्वयं च सर्वकृतज्ञो नान्यतिच न पृष्ठवान् अथ तां नियतात्मानं तपसेति धृतोद्धतमान् प्रोवाच मनसा स्मृत्वा शङ्करं भक्तवत्सलं वसिष्ठ उवाच परमं यो महत्तेजः परमं यो महत्तपः परमः परमाराध्यः शम्भुर्मनसि धार्यताम धर्मार्थकाममोक्षाणां य एकत्वादिकारणं तमेकं जगतामाद्यं भजस्व पुरुषोत्तमं मन्त्रेणानेन देवेशं शम्भुं भज शुभानने तेन ते सकलावाप्तिर्भविष्यति न संशयः ॐ नमः शङ्करायेति ओमित्यन्तेन सन्ततं मौनं तपः समारभ्यं तन्मे निगदतः शृणु स्नानं मौनेन कर्तव्यं मौनेन हरपूजनं द्वयोः पूर्णजलाहारं प्रथमं षष्ठकालयोः तृतीये षष्ठकाले तु उपवासपरा भवेत् एवं तपः समाप्त्यो वा षष्ठे काले क्रिया भवेत् एवं मौनतपस्याख्या ब्रह्मचर्यफलप्रदा सर्वाभीष्टप्रदा देवी सत्यं सत्यं न संशयः एवं चित्ते समुद्दिश्य कामं चिन्तय शङ्करं स ते प्रसन्न इष्टार्थं चिरादेव दास्यति ब्रह्म उवाच उपविश्य वसिष्ठेथ सन्ध्याये तपसः क्रियात् तामाभाष्य यथा न्यायं तत्रैवान्तर्दधे मुनिः इति श्रीशिवमहापुराणे द्वितीयां रुद्रसंहितायां द्वितीयसतिखण्डे सन्ध्याचरित्रवर्णनं नाम पंचमो अध्यायः। जय गुरुजी।